अथ षष्ठोऽध्यायः श्रीशुक उवाच वीरोपाकेतो माञ्चम्भोरम्भरीश सुतास्त्रयः वीरोपात्पृषदश्वो भूत्तत्पुत्रस्तु रथीतरः रथीतरस्या प्रजस्य भार्यायां तन्तवेर्थितः अङ्गिरातनयामास ब्रह्मवर्चस्विनस्सुतान् एते क्षेत्रे प्रसूता वै पुनस्त्वाङ्गिरसा स्मृताः रथीतराणां प्रवराः क्षत्रोपेताद्विजातयः शुवतस्तो मनोर्यज्ञे इक्ष्वाकुर्घ्राणतक्सुतः तस्य पुत्रः शतज्येष्ठा विकुक्षीनिमिदण्डकाः तेषां पुरस्तादभवन् नार्यावर्ते नृपानृप पञ्चविंशति पश्चाच्च त्रयो मध्ये परेण्यतः स एकदाष्टकाश्राद्धे इक्ष्वाकुसुतमादिशत् मांसमानीयतां मेध्यं विकुक्षे गच्छमाचिरम् तथेति स वनं गत्वा मृगान् हत्वा गृहार्हणान् श्रान्तो बुभुक्षितो वीरः शशं चाददपस्मृतिः शेषं निवेदयामास पित्रे तेन च तद्गुरुः चोदितप्रोक्षणायाः दुष्टमेतदकर्मकम् ज्ञात्वा पुत्रस्य तत्कर्म गुरुणाभिहितं नृपः देशान् निःसारयामास सुतं त्यक्तविधिं मृषा स तु विप्रेण संवादम् जापकेन समाचरन् त्यक्त्वा कलेवरं योगी सत्तेनावापयत्परम् पितुर्योपरतेभ्येत्य विकुक्षे पृथिवीमिमां शासदीजे हरिं यज्ञैः शशाध इति विश्रुतः पुरञ्जयस्तस्य सुत इन्द्रवाह इति रितः ककुत्स्त इति चाप्युक्तः शृणु नामानि कर्मभिः कृतान्त आसीत् समरो देवानां सह दानवैः पार्ष्णिग्राहो वृतो वीरो देवैर्दैत्यपराजितैः वचनाद्येव देवस्य विष्णोर्विश्वात्मनप्रभोः वाहनत्वे वृतस्तस्य बभूवेन्द्रो महावृषः सन्नद्धो धनुर्दिव्यम् आदाय विशिखाच्छितान् सन्नद्धो धनुर्दिव्यम् आधाय विशिखाञ्छितान् स्तूयमानः समारुह्य युयुत्सु ककुधिस्थितः तेजसा यायितो विष्णोः पुरुषस्य परात्मनः प्रतीच्यां दिशि दैत्यानां न्यरुणत्रिदशैपुरम् तैस्तस्य चाभूत्प्रधनं तुमूलं लोमहर्षणं यमाय भल्लैरणयत् दैत्यान्येभियोर्मृधे तस्येषोपाथाभिमुखं
युगान्ताग्निमिवोल्बणम् विसृज्य दुद्रुवुर्दैत्या हन्यमाना स्वमालयम् जित्वा पुरं धनं सर्वं सश्रीकं वज्रपाणये प्रत्ययच्छत्स राजर्षेर् इति नामभिराहृतः पुरञ्जयस्य पुत्रोऽभूत् एनास्तत्सुतः पृतुः विश्वरन्धिस्ततश्चन्द्रो युवनाश्वश्च तत्सुतः शाभस्तस्तत्सुतो येन शाभस्ति निर्ममे पुरी बृहदश्वस्तु शाभस्तेस्तथ कुवलयाश्वकः यप्रियार्थमुतङ्कस्य धुन्धुनामासुरं बली सुतानामेकविंशत्या सहस्रैरहनद्वृतः धुन्धुमारयति ख्यातस्तत्सुतास्ते च जज्वलुः धुन्धोर्मुखाग्निना सर्वे त्रय एवावशेषिताः दृढाश्वकपिलाश्वश्च भद्राश्व इति भारत दृढाश्वपुत्रो हर्यश्वो निकुम्भस्तत्सुतः स्मृतः बर्हणाश्वो निकुम्भस्य कुशाश्वोत्तास्य सेनजित् युवनाश्वो भवत्तस्य सोनपत्यो वनं गतः भार्याशतेन निर्विन्न ऋषयोस्य कृपालवः इष्टिं स्म वर्तयाञ्चक्रोरैन्द्रीं ते सुसमाहिताः राजा तद्यज्ञसदनं प्रविष्टो निशीतर्षितः दृष्ट्वा शयानान् विप्रांस्तान् पपो मन्त्रजलं स्वयम् उत्थितास्ते निशाम्याथ भ्युधकं कलशं प्रभो पप्रच्छुक्कस्य कर्मेदं पीतं पुंसवनं जलम् राज्ञापीतं विदित्वाथ ईश्वरप्रहीतेन ते ईश्वराय नमश्चक्रोर्अहो दैव बलं बलम् ततःकाल उपावृत्ते कुङ्क्षिं ततःकाल उपावृत्ते कुक्षिं निर्भिद्य दक्षिणं युवनाश्वस्य तनयश्चक्रवर्ती जजानः कं धास्यति कुमारोऽयं स्तन्यं रोरूयते भृशम् मां धाता वत्स मारुधीरितेन्द्रो देशिनी मदात् न ममार पिता तस्य विप्रदेव प्रसादतः युवनाश्वोऽथ तत्रैव तपसा सिद्धिमन्वगात् त्रसद्दस्योरितीन्द्रोऽङ्गविदधे नाम तस्य वै यस्मात्त्रसन्ते ह्युद्विग्ना दस्यवो रावणादयः यौवनाश्वोतमान्धाता चक्रवर्त्यवनिं प्रभुः सप्तद्वीपवतीमेकः शशासच्युत तेजसा ईजे च यज्ञं क्रतुभिरात्मविद्भूरि दक्षिणैः सर्वदेवमयं देवं सर्वात्मकमतीन्द्रियं द्रव्यं मन्त्रोऽभिधिर्यज्ञो यजमानस्तत्र द्विजः
धर्मो देशश्च कालश्च सर्वमेतत् यदात्मकम् यावत् सूर्य उदेति स्म यावच्च प्रतीतिष्ठते सर्वं तद्यौवनाश्वस्य मां धातु क्षेत्रमुच्यते शशबिन्दोर्दुहितरे बिन्दुमत्यामधा नृपः पुरुकोत्समं बरीशं मुचुकुन्दं च योगिनं तेषां स्वसार पञ्चाशत् सौभरिं भव्रिरेपतिम् यमुनान्तर्जले मग्नस्तप्यमानपरन्तपः निर्वृतिं मीनराजस्य वीक्ष्य मैथुनधर्मिणः जातस्पृहो नृपं विप्रः कन्यामेकामयाचत सोऽप्याह गृह्यतां ब्रह्मन् कामं कन्या स्वयंवरे सविचिन्त्या प्रियं स्त्रीणां जरठो यमसम्मतः वलीपलीत एजत्क इत्यहं प्रत्युदाहृतः साधयिष्ये तथात्मानं सुरस्त्रीणामपेप्सितम् किं पुनर्मनोजेन्द्राणाम् इति व्यवसितः प्रभुः मुनिप्रवेशितः क्षत्रो कन्यान्तःपुरमृद्धिमत् व्रतश्च राजकन्याभिर्एकपञ्चाशतावरः तासां कलेरभूत् भूयांस्तदर्ते पोह्य सौहृदं तासां कलिरभूत् भूयांस्तदर्ते पोह्य सौहृदं ममानुरूपो नायं व इति तद्गतचेतसाम् स बह्वृचस्ताभिरपारणीय तपःश्रियानर्घ्य परिच्छदेषु गृहेषु नानोपवनामलाम्बः सरस्सु सौगन्धिककाननेषु सरस्सु सौगन्धिककाननेषु महार्हशय्यासनवस्त्रभूषणस्नानानुलेपाभ्यवहारमाल्यकैः स्वलङ्कृतस्त्रीपुरुषेषु नित्यदा रेमेणुगायद्विजभृङ्गवन्दिषु यद्गार्हस्थ्यं तु संवीक्ष्य तद्वीपवतीपतिः विस्मितस्तम्भमजहात् सार्वभौमश्रियान्वितम् एवं गृहेष्वभिरतो विषयान् विविधैः सुकैः सेवमानो न चातुष्यत् अज्यस्थोकैरिवाणलः स कदाचित् उपासीन आत्मापह्नवमात्मनः ददर्श बह्वृचाचार्यो मीनसङ्गसमुत्थितम् अहो इमं पश्यत मे विनाशं तपस्विनः सच्चरितव्रतस्य अन्तर्जले वारि चरप्रसङ्गात् प्रच्यावितं ब्रह्मचरं धृतं यत् सङ्गं त्यजेत मिथुनव्रतीनामुमुक्षुः सर्वात्मना न विसृजेद्बहिरिन्द्रियाणि
एकश्चरन् रहसि चित्तमनन्ते ईशे युञ्झेत तद्व्रतिषु साधुषु चेत्प्रसङ्गः एकस्तपस्व्यः मताम्भसि मत्स्य सङ्गात् पञ्चाशदासमुत पञ्चसहस्रसर्गः नान्तं व्रजाम्युभयकृत्यमनोरथानां मायागुणैर्हृतमतेर्विषयेऽर्थभावः एकं वसन् गृहे कालं विरक्तो न्यासमास्थितः वनं जगामानुययुस्तत्पत्न्यपतिदेवताः तत्र तप्त्वा तपस्तीक्ष्णम् आत्मकर्षणमात्मवान् सहैवाग्निभिरात्मानं युयोज परमात्मनि ता स्वपत्योर्महाराज निरीक्ष्याध्यात्मिकीं गतिम् अन्वीयुस्तत्प्रभावेण अग्निं शान्तमिवार्चिषः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सौभर्याख्याणे षष्ठोऽध्यायः।